नमः हरि ओम तस्मै नो भूभागुसविरागुसविस्तारिक्षो अष्टनेमिः सुसिनो तो मृगस्वामरुतः श्रीमातरः शुभं जावानो विदते कुजगमयः अनुजुवामनवः सूरजगतो विश्वेनो देवा अवसागवन्यः भद्राङ्गरणेभिः तृणयामदेवा भद्रामस्येवाक्षवेत्राः स्थिरैरङ्गैस्तुष्वागुंसनो विरते महिदेवहितं जदा पितरो भवन्ति मानो भ्यारी निकलायवन्तो अतिथिदेवरतिरन्तरिजमतिर्माता सविता शान्ति शान्तिराभा शान्तिरोगदया शान्ति वनस्पतयः शान्तिष्वे देवाः शान्ति ब्रह्मशान्ति सर्वगं शान्तिरेव शान्तिः सामा शान्तिरेधि जदोषतः समीयते तमोरोमेन् कुरुतनः हाथ जोड़कर नमस्कार करो समकष्टैक दंतस्य कपिलोकजकर्णकः लंबोदरस्य वटोर्गणनाथो विनायकः विनायको वालसैतानि नामानि च वडेश्वर्यादि संग्रामे समरसेवा विघ्नस्तस्य जायते वदनवदव्याये सर्वविघ्नोपशान्तये निर्वेणं कुरुमे देव त्र्यम्बके गौरी नारायणी नमोस्तुते भैरवाय नमस्तुभ्यं मनुज्ञां साधुमनसि गुरुदेवो वैश्वानरो ब्रह्मा तस्मै श्री गुरुवे नमः लक्ष्मीनाभ्यां नमः वाणीन्द्रवाभ्यां नमः मातापितृभ्यो नमः कुलदेवताभ्यो नमः रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः देवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः ब्राह्मणेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः नमो नमः